ऊपर रखो इधर वस्तर इंकेंटे पड़को ओके चपल पुनः शुद्धोरिकाश्रणं स्नपयामि शुद्धोरिकाश्रणानन्तरम् ओम श्री दुर्गा देवता भी नमः भवान शंकराचार्येश्वरः नन्दीश्वर स्वामी नमो नमः शुद्धोरिकाश्रण आजयन स्नपयामि ओम श्री भवान शंकराचार्येश्वरः धन्वनागा धन्वनाजये मदन्वना तीव्र आसमदो अजये मा यदि आज स्नानं स्नपयामि आज स्नानानन्तरम् पुनः शुद्धोरिकाश्रणं स्नपयामि ओम शुद्ध धनुषत्रोरपकामं कृणोति धन्वनः सर्वाः प्रदेशो जयेम
धनुषित्रोरपकामं कृणोति धनुणाः सर्वाः प्रदिशो जयेमा ॐ श्री दुर्गा देवताभ्य नमो नमः इति मधुना स्नपयामि। धनुषित्रोरपकामं कृणोति धनुणाः सर्वाः प्रदिशो जयेमा। शकरेण स्नापयामि। ईर्यापना पुष्पायाच्च पुष्पिणीः बृहस्पतिस्तानामुञ्चन्द्वगुम्मसः। ॐ श्री भवानी शङ्कराधरस्वामी नमः। दुर्गा देवतायै नमो नमः। यापर्णैर्यापना पुष्पायाच्च पुष्पिणीः बृहस्पतिस्तानामुञ्चन्द्वगुम्मसः। या परणीर्यापला पुष्पायाच पुष्पिणीः बृहस्पतिस्तानामुञ्चन्द्वगुम्मसः। पलोदगाष्टाणं समर्पयामि। पलोदगाष्टाणानां तर्पणः पुष्पं वेदा पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमान्मपान् पुष्पवान् प्रजावान् पशुवान् भवति योपामायतनं वेदा आयतनवान् भवति। हस्तघ्नो विश्ववैनानि विद्मापमांसं परिपाद विश्वतः। ॐ दुर्गायै नमो नमः। हरिद्रोदक अभिषेकं समर्पयामि। अहिरे भोगे परिहेति बाहुं जायाय दिम्बरिपादमनः। हस्तघ्नो विश्ववैनानि विद्मापमांसं परिपाद विश्वतः। इति हरिद्रोदकाष्टणं समर्पयामि। ॐ श्री दुर्गायै नमो नमः। हरिद्रोदकानन्तरं हरिद्रगाष्टाणानन्तरम् अहिरे भोहे श्रीवालिहाकाराय सरस्वते इन्द्राणि महुदये वरुणानीन्वस्ते कुङ्कुमोदका अभिषेकं समर्पयामि। ॐ श्री दुर्गाय नमो नमः। रागुङ्गूर्या श्रीवालिहाकाराय सरस्वते इन्द्राणि महुदये वरुणानीन्वस्ते कुङ्कुमादिविलेपणं समर्पयामि। कुङ्कुमोदकाष्टाणानन्तरम् अङ्गरीष्णीम् ईश्वरीहं सर्वभूतानां ताम्यवह्वये श्रियम्। ॐ गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीष्णीम् ईश्वरीहं सर्वभूतानां ताम्यवह्वये श्रियम्। ॐ श्रीदुर्गाय नमो नमः। गन्धोदगाश्रणं समर्पयामि। सणपरुषादति दुर्गान् विश्वानावेव सुन्दृतातिग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु शिष्टान् दुर्गान् देवीं शरणमहं प्रबुद्धे सुतरसुतरसे नमः। अग्ने त्वम्पारयानव्यवस्मान् स्वस्तिभिरति दुर्गान् विश्वाः ऊक्षपृथिवे बहुलान् अवर्वे भवातोकाय तनयायशंयोः विश्वानिणो दुर्गः जातवेरस्सिन्दन्ननावधृतातिपरुषैः अग्ने अत्रिवण्मनसा गृणाणोऽस्माकं बोद्धपिता तनूनाम् कृतनाचितहुं सहमानमुग्रमग्रे दधि दुर्गान् विश्वा नाविवसुन्दन्दुरुदादिग्निः तामग्निवरुणान् तपसा ज्वलन्तीं वैरोषणीं कर्मफलैषष्टाम् दुर्गां देवीं शरणमहं प्रबुद्धे सुतरसुतरसे नमः। अग्ने त्वं पारयानव्योऽस्मान् स्वस्तिभिरति दुर्गान् विश्वाः पूक्ष पृथिवे बहुलान् अर्वे भवातोकाय तन्यायशंयोः विश्वानिनो दुर्गः जातवीरसिन्दन्ननावधृतातिपरुषे अग्ने अत्रिवण्मनसा गृणोऽस्माकं बोधपिता तनूनाम् कृतनाचितहुं सहमानमुग्रमग्रोवेव परमास्तरस्तादो सणपरुषादति दुर्गान् विश्वाक्षामद्देवदुर्गादिग्निः प्रत्नाश्रमेभ्यो अध्वरे सना